श्रीवत्सचिह्नमिश्रेभ्यो नमवुक्तिमधीमहे यदुक्तयस्त्रयीकण्ठे यान्ति मङ्गलसूत्रताम्। स्वस्ति श्रीर्दिशदादशेषजगतां सर्गोपसर्गस्थितिः स्वर्गं दुर्गतिमापवर्गिकपदं सर्वं च कुर्वन् हरिः यस्यावीक्ष्य मुखं तदिङ्गितपराधीनो विधत्तेऽखिलम् क्रीडेयं खलु नान्यथास्य रसदा स्यादैकरस्यात्तया। हे श्रीर्देवि समस्तलोकजननीं त्वां स्तोतुमिहामहे युक्तां भावय भारतीं त्रिगुणय प्रेम प्रधानां धियं भक्तिं बन्धय नन्दयाश्रितमिमं दासं जनं तावकं लक्ष्यं लक्ष्मि कटाक्षवीचि विसृतेस्ते स्यामचामी वयं स्तोत्रं नाम किमामनन्ति कवयो यद्यन्यदीयान् गुणान् अन्यत्र त्वसतोऽधिरोप्य फणितिः सा तर्हि वन्द्या त्वयि सम्यक् सत्यगुणाभिवर्णनमधो ब्रूयुः कथं तादृशी वाग्वाचस्पतिनापि शक्यरचना त्वत्सद्गुणार्णो निधौ। ये वाचां मनसां च दुर्ग्रहतया ख्याता गुणास्तावकाः तानेव प्रतिसाम्बुजिह्वमुदिता हैमामिका भारती। हास्यं तत्तु न मन्महे न हि चकोर्येकाखिलां चन्द्रिकां नालं पातुमिति प्रगृह्य रसनामासीत सत्यां तृषी। क्षोदीयानपि दुष्टबुद्धिरपि निस्नेहोऽप्यनीहोऽपि ते कीर्तिं देवि लिहन्नहं न च बिभेम्यज्ञो न जिह्रेमि च। दुष्येत् सा तु न तावता न हि शुनालीढापि भागीरथी दुष्येच्छ्वापि न लज्जते न च बिभेत्यार्तिस्तु शाम्येच्छुनः। ऐश्वर्यं महदेव वाल्पमधवा दृश्येत पुंसां हीयते तल्लक्ष्म्याः समुदीक्षणात् तव यतः सार्वत्रिकं वर्तते। तेनैतेन न विस्मयेम हि जगन्नाथोऽपि नारायणः धन्यं मन्यत ईक्षणात् तव यतः स्वात्मानमात्मेश्वरः। ऐश्वर्यं यदशेषपुंसि यदिदं सौन्दर्यलावण्ययोः रूपं यच्च हि मङ्गलं किमपि यल्लोके सदित्युच्यते तत्सर्वं त्वदधीनमेव यदतः श्रीरित्यभेदेन वा यद्वा श्रीमतीदृशेन वचसा देवि प्रधामश्नुते। देवि त्वन्महिमावधिर्न हरिणा नापि त्वया ज्ञायते यद्यप्येवमथापि नैव युवयोः सर्वज्ञता हीयते। यन्नास्त्येव तदज्ञतामनुगुणां सर्वज्ञताया विदुः व्योमाम्भोजमिदन्तयाखिलविदन् भ्रान्तोऽयमित्युच्यते। लोके वनस्पति बृहस्पति तारतम्यं यस्याः प्रसाद परिणाममुदाहरन्ति सा भारती भगवती तु यदीयदासी तां देवदेव महिषीं श्रियमाश्रयामः। यस्याः कटाक्षमृदुवीक्षणदीक्षणेन सद्यः समुल्लसितपल्लवमुल्ललास विश्वं विपर्यय समुत्थ विपर्ययं प्राक् तां देवदेव महिषीं श्रियमाश्रयामः।
యస్యాః కటాక్షవీక్షాక్షణలక్ష్యం లక్షితా మహేశాः స్యుః శ్రీరంగరాజమహిషీ సా మామపి వీక్షతాం లక్ష్మీ.